ॐ कुं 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 शब्दरतः। क्रुं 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 परायणः। कविकण्ठस्थित कैं ह्रीं हूं कं कं कविपूर्णः। कपालं कज्जलं सामा कज्जलं प्रियतोषितः। कपालमालाभरणः कपालकरभूषणः। कपालपात्रसन्तुष्ट कपालार्घ्यं परायणः। कदम्बं पुष्पसम्पूज्य कबन्धपुष्पहोमदः। कुलप्रिय कुलधर कुलधारकुलेश्वरः। कौलव्रताधरकर्म कामकेलीप्रियक्रतुः। कलहं ह्रीं मन्त्रवर्णं कलहं ह्रीं स्वरूपिणः। कङ्कालभैरवो देवो कङ्कालभैरवेश्वरः। कादम्बरी पानरत तथा कादम्बरी कलः। करालभैरवानन्द करालभैरवेश्वरः। करालकलधारार कपर्देशवरप्रदः। करवीरप्रियप्राण करवीरप्रपूजनः। कपालहादकालकण्ठ कुटस्थकोटराश्रयः। करुणः करुणावास कौतुके कालिकापतिः। कठिनः कोमलः कर्ण कृत्तिवासकलेवरः। कलानिधि कीर्तिनाथ कामेन हृदयं गयम्। कृष्णकातिपदी कौल कुलचूडामणिकुलः। कलाञ्जनसमाकार कालाञ्जननिवासिनः। कौपीनधारि कैवर्त्य कृतवीर्यकपिध्वजः। कामरूप कामगते कामयोगपरायणः। कामसन्तरारण कामगेहनिवासिनः। कालिकारमणः काली नायकः कालिकाप्रतिः। कालिशः कालिकाकान्त कल्पमलातमत्तमः। कुलटाचुम्बकोद्युक्त कलाटाकुचमर्दनः। केरलाचारनिपुण करेलेन्द्रगृहस्थितः। कस्तूरीतिलकानन्द कस्तूरीतिलकप्रियः। कस्तूरीहेमसन्तुष्टा कस्तूरीतर्मणोद्यतः। कस्तूरीमार्जनोद्युत्य कस्तूरीकुण्डमञ्जनः। कामिनीपुष्पनिलय कामिनीपुष्पभूषणः। कामिनीकुण्डसंलग्न कामिनीकुण्डमध्यगतः। कामिनीमादनाराध्य कामिनीमाततोषतः। काममञ्जरिणारणिता कामदेवप्रियात्तुरः। कर्पूरमोदरुचिर कर्मदोमोदधारिणः। कर्पूरमालाभरण कर्पूरार्णवमध्यगतः। क्रक्कसक्रकराराध्य कपालपुष्परूपिणः। कुलशः कुलशाकर्णी कुकसासङ्गतोषितः। कुलाराच च मध्यस्थ्य काश्मीरकरवीभृतः। कटुस्थः क्रूरदृष्टिश्च केशवासक्तमानसः। कुम्भीनसः भूषणाढ्य कुम्भीनीवदनोद्यतः। नाम्ना अष्टोत्तरशतं स्तुत्वा महाकालदेवं। ककारलालिजगद्वन्द्यं गोपनीयं प्रयत्नतः। य इदं पठते प्रातः त्रिसन्धं वा पठेन्नरः। वाञ्छितं समवाप्नोति नात्र कार्या विचारणा। लभते ह्यजलक्ष्मीं देवानामपि दुर्लभं। पूजाकाले जपन्ते च पठतेत विषेत्ततः। यः पठेत् साधकाधीश कालिरूपो हि वर्षतः। पठेद् वा पठयेद्वापि शृणोति श्रावयेदपि। भस्मसन्तबलेनाद्देवी सर्वग्रहविनाशनं। दब्धा पुत्रलभं देवी नात्र कार्या विचारिणा। गोपनीयं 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 प्रयत्नतः। स्वरो निवार गोप्तव्यं न देयं यस्य कस्यचित्। महाकाल महाकाय महाकाल जगत्पते। महाकाल महायोगेन महाकाल नमोस्तुते। महाकाल महादेव महाकाल महाप्रभो। महाकाल महारुद्र महाकाल नमोऽस्तु ते। महाकाल महाज्ञान महाकाल तपोहनं महाकाल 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 नमोऽस्तु ते। भवाय च नमस्तुभ्यं शर्वाय च नमो नमः। रुद्राय च नमस्तुभ्यं पशूनां पतये नमः। उग्राय च नमस्तुभ्यं महादेव नमो नमः। भीमाय च नमस्तुभ्यं अब्दाये नमो नमः। ईश्वराय नमस्तुभ्यं तत्पुरुषाय वै नमो नमः। सद्योजाता नमस्तुभ्यं शुक्लवर्णा नमो नमः। अधःकालाग्निरुद्राय रुद्ररूपाय वै नमः। स्थित उत्पत्तिलयानां च हेतुरूपाय वै नमः। परमेश्वररूपस्त्वं नीलकण्ठ नमोऽस्तु ते। पवनाम नमस्तुभ्यं हुताशाय नमोऽस्तु ते। सोमरूप नमस्तुभ्यं सूर्यरूपं नमोऽस्तु ते। यजमान नमस्तुभ्यं आकाशाय नमो नमः। सर्वस्वरूप नमस्तुभ्यं विश्वरूप नमोऽस्तु ते। ब्रह्मरूपं नमस्तुभ्यं विष्णुरूपं नमोऽस्तु ते। रुद्ररूपं नमस्तुभ्यं महाकाल नमोऽस्तु ते। स्थावराय नमस्तुभ्यं जङ्गमाय नमो नमः। नम उभयं रूपाभ्यां शाश्वताय नमो नमः। हुङ्कारो हुङ्करं नमस्तुभ्यं निष्कलाय नमो नमः। महाकाल महाकाय महाकाल जगत्पते महाकाल महायोगिन महाकाल नमोऽस्तु ते। ॐ नमः इति। ॐ कुं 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 शब्दरतः क्रुं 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 परायणः कविकण्ठस्थित कैं ह्रीं हूं कं कं कविपूर्णः कपालं कज्जलं सामा कज्जलं प्रियतोषितः कपालमालाभरणः कपालकरभूषणः कपालपात्रसन्तुष्ट कपालार्घ्यं परायणः कदम्बं पुष्पसम्पूज्य कबन्धपुष्पहोमदः कुलप्रिया कुलधर कुलधारकुलेश्वरः कौलव्रताधरकर्म कामकेलीप्रियक्रतुः कलहं ह्रीं मन्त्रवर्णं कलहं ह्रीं स्वरूपिणः कङ्कालभैरवो देवो कङ्कालभैरवेश्वरः कादम्बरी पानरत तथा कादम्बरी कलः करालभैरवानन्द करालभैरवेश्वरः करालकलधारार कपर्देशवरप्रदः करवीरप्रियप्राण करवीरप्रपूजनः कपालहादकालकण्ठ कुटस्थकोटराश्रयः करुणः करुणावास कौतुके कालिकापतिः कठिनः कोमलः कर्ण कृत्तिवासकलेवरः फलानिधि कीर्तिनाथ कामेन हृदयं गयं कृष्णकातिपदी कौल कुलचूडामणिकुलः कलाञ्जनसमाकार कालाञ्जननिवासिनः कोपीनधारि कैवर्त्य कृतवीर्यकपिध्वजः कामरूप कामगते कामयोगपरायणः कामसन्तरारण कामगेहनिवासिनः कालिकारमणः काली नायकः कालिकाप्रतिः कालिशः कालिकाकान्त कल्पमलातमत्तमः कुलटाचुम्बकोद्युक्त कलाटाकुचमर्दनः केरलाचारनिपुण करेलेन्द्रगृहस्थितः कस्तूरीतिलकानन्द कस्तूरीतिलकप्रियः कस्तूरीहेमसन्तुष्टा कस्तूरीतर्मणोद्यतः कस्तूरीमार्जनोद्युत्य कस्तूरीकुण्डमञ्जनः कामिनीपुष्पनिलय कामिनीपुष्पभूषणः कामिनीकुण्डसंलग्न कामिनीकुण्डमध्यगतः कामिनीमादनाराध्य कामिनीमाततोषतः काममञ्जरिणारणिता कामदेवप्रियात्तुरः। कर्पूरमोदरुचिर कर्मदो मोदधारिणः कर्पूरमालाभरण कर्पूरार्णवमध्यगतः क्रक्कसक्रकराराध्य कपालपुष्परूपिणः कुलशः कुलशाकर्णी कुकसासङ्गतोषितः कुलाराच च मध्यस्थ्य काश्मीरकरवीभृतः कटुस्थः क्रूरदृष्टिश्च केशवासक्तमानसः कुम्भीनसः भूषणाढ्य कुम्भिनीवदनोद्यतः। नाम्ना अष्टोत्तरशतं स्तुत्वा महाकालदेवं ककारलालिजगद्वन्द्यं गोपनीयं प्रयत्नतः। य इदं पठते प्रातः त्रिसन्धं वा पठेन्नरः वाञ्छितं समवाप्नोति नात्र कार्या विचारणा। लभते लक्ष्मीं देवानामपि दुर्लभं पूजाकाले जपन्ते च पठतेत विषेत्ततः। यः पठेत् साधकाधीश कालिरूपो हि वर्षतः पठेद् वा पठयेद्वापि शृणोति श्रावयेदपि। भस्मसन्तबलेनाद्देवी सर्वग्रहविनाशनं दब्धा पुत्रलभं देवी नात्र कार्या विचारिणा। गोपनीयं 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 प्रयत्नतः स्वरो निवार गोप्तव्यं न देयं यस्य कस्यचित्। महाकाल महाकाय महाकाल जगत्पते महाकाल महायोगेन महाकाल नमोस्तुते। महाकाल महादेव महाकाल महाप्रभो महाकाल महारुद्र महाकाल नमोस्तुते। महाकाल महाज्ञान महाकाल तपोहनं महाकाल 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 नमोस्तुते। भवाय च नमस्तुभ्यं शर्वाय च नमो नमः। रुद्राय च नमस्तुभ्यं पशूनां पतये नमः। उग्राय च नमस्तुभ्यं महादेव नमो नमः। भीमाय च नमस्तुभ्यं अब्दाये नमो नमः। ईश्वराय नमस्तुभ्यं तत्पुरुषाय वै नमो नमः। सद्योजाता नमस्तुभ्यं शुक्लवर्णा नमो नमः। अधःकालाग्निरुद्राय रुद्ररूपाय वै नमः। स्थित उत्पत्तिलयानां च हेतुरूपाय वै नमः। परमेश्वररूपस्त्वं नीलकण्ठ नमोऽस्तु ते। पवनाम नमस्तुभ्यं हुताशाय नमोऽस्तु ते। सोमरूप नमस्तुभ्यं सूर्यरूपं नमोऽस्तु ते। यजमान नमस्तुभ्यं आकाशाय नमो नमः। सर्वस्वरूप नमस्तुभ्यं विश्वरूप नमोऽस्तु ते। ब्रह्मरूपं नमस्तुभ्यं विष्णुरूपं नमोऽस्तु ते। रुद्ररूपं नमस्तुभ्यं महाकाल नमोऽस्तु ते। स्थावराय नमस्तुभ्यं जङ्गमाय नमो नमः। नम उभयं रूपाभ्यां शाश्वताय नमो नमः। हुङ्कारो हुङ्करं नमस्तुभ्यं निष्कलाय नमो नमः। महाकाल महाकाय महाकाल जगत्पते महाकाल महायोगिन महाकाल नमोऽस्तु ते। ॐ नमः इति। ॐ कुं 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 शब्दरतः क्रुं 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 परायणः कविकण्ठस्थित कैं ह्रीं हुं कं कं कविपूर्णः कपालं कज्जलं सामा कज्जलं प्रियतोषितः कपालमालाभरणः कपालकरभूषणः कपालपात्रसन्तुष्ट कपालार्घ्यं परायणः कदम्बं पुष्पसम्पूज्य कबन्धपुष्पहोमदः कुलप्रिय कुलधर कुलधारकुलेश्वरः कौलव्रताधरकर्म कामकेलीप्रियक्रतुः कलहं ह्रीं मन्त्रवर्णं कलहं ह्रीं स्वरूपिणः कङ्कालभैरवो देवो कङ्कालभैरवेश्वरः कादम्बरी पानरत तथा कादम्बरी कलः करालभैरवानन्द करालभैरवेश्वरः करालकलधारार कपर्देशवरप्रदः करवीरप्रियप्राण करवीरप्रपूजनः। कपालहादः कालकण्ठ कुटस्थकोटराश्रयः। करुणः करुणावास कौतुके कालिकापतिः। कठिनः कोमलः कर्ण कृत्तिवासकलेवरः। कलानिधि कीर्तिनाथ कामेन हृदयं गयम्। कृष्णकातिपदी कौल कुलचूडामणिकुलः। कलाञ्जनसमाकार कालाञ्जननिवासिनः। कौपीनधारि कैवर्त्य कृतवीर्यकपिध्वजः। कामरूप कामगते कामयोगपरायणः। कामसन्तरारण कामगेहनिवासिनः। कालिकारमणः काली नायकः कालिकाप्रतिः। कालिशः कालिकाकान्त कल्पमलातमत्तमः। कुलटाचुम्बकोद्युक्त कलाटाकुचमर्दनः। केरलाचारनिपुण करेलेन्द्रगृहस्थितः। कस्तूरीतिलकानन्द कस्तूरीतिलकप्रियः। कस्तूरीहेमसन्तुष्टा कस्तूरीतर्मणोद्यतः। कस्तूरीमार्जनोद्युत्य कस्तूरीकुण्डमञ्जनः। कामिनीपुष्पनिलय कामिनीपुष्पभूषणः। कामिनीकुण्डसंलग्न कामिनीकुण्डमध्यगतः। कामिनीमादनाराध्य कामिनीमाततोषतः। काममञ्जरिणारणिता कामदेवप्रियात्तुरः। कर्पूरमोदरुचिर कर्मदोमोदधारिणः। कर्पूरमालाभरण कर्पूरार्णवमध्यगतः। क्रक्कसक्रकराराध्य कपालपुष्परूपिणः। कुलशः कुलशाकर्णी कुकसासङ्गतोषितः। कुलाराच च मध्यस्थ्य काश्मीरकरवीभृतः। कटुस्थः क्रूरदृष्टिश्च केशवासक्तमानसः। कुम्भीनसः भूषणाढ्य कुम्भीनीवदनोद्यतः। नाम्ना अष्टोत्तरशतं स्तुत्वा महाकालदेवं। ककारलालिजगद्वन्द्यं गोपनीयं प्रयत्नतः। य इदं पठते प्रातः त्रिसन्धं वा पठेन्नरः। वाञ्छितं समवाप्नोति नात्र कार्या विचारणा। लभते ह्यजलक्ष्मीं देवानामपि दुर्लभं। पूजाकाले जपन्ते च पठतेतविषेत्ततः। यः पठेत् साधकाधीश कालिरूपो हि वर्षतः। पठेद् वा पठयेद्वापि शृणोति श्रावयेदपि। भस्मसन्तबलेनाद्देवी सर्वग्रहविनाशनं। दब्धा पुत्रलभं देवी नात्र कार्या विचारिणा। गोपनीयं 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 प्रयत्नतः। स्वरो निवार गोप्तव्यं न देयं यस्य कस्यचित्। महाकाल महाकाय महाकाल जगत्पते। महाकाल महायोगेन महाकाल नमोस्तुते। महाकाल महादेव महाकाल महाप्रभो। महाकाल महारुद्र महाकाल नमोस्तुते। महाकाल महाज्ञान महाकाल तपोहनम। महाकाल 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 नमोस्तुते। भवाय च नमस्तुभ्यं शर्वाय च नमो नमः। रुद्राय च नमस्तुभ्यं पशूनां पतये नमः। उग्राय च नमस्तुभ्यं महादेव नमो नमः। भीमाय च नमस्तुभ्यं अब्दाये नमो नमः। ईश्वराय नमस्तुभ्यं तत्पुरुषाय वै नमो नमः। सद्योजाता नमस्तुभ्यं शुक्लवर्णा नमो नमः। अधःकालाग्निरुद्राय रुद्ररूपाय वै नमः। स्थित उत्पत्तिलयानां च हेतुरूपाय वै नमः। परमेश्वररूपस्त्वं नीलकण्ठ नमोऽस्तु ते। पवनाम नमस्तुभ्यं हुताशाय नमोऽस्तु ते। सोमरूप नमस्तुभ्यं सूर्यरूपं नमोऽस्तु ते। यजमान नमस्तुभ्यं आकाशाय नमो नमः। सर्वस्वरूप नमस्तुभ्यं विश्वरूप नमोऽस्तु ते। ब्रह्मरूपं नमस्तुभ्यं विष्णुरूपं नमोऽस्तु ते। रुद्ररूपं नमस्तुभ्यं महाकाल नमोऽस्तु ते। स्थावराय नमस्तुभ्यं जङ्गमाय नमो नमः। नम उभयं रूपाभ्यां। शाश्वताय नमो नमः। हुङ्कारो हुङ्करं नमस्तुभ्यं निष्कलाय नमो नमः। महाकाल महाकाय महाकाल जगत्पते महाकाल महायोगिन महाकाल नमोऽस्तु ते। ॐ नमः इति। ॐ कुं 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 शब्दरतः क्रुं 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 परायणः कविकण्ठस्थित कैं ह्रीं हुं कं कं कविपूर्णः कपालं कज्जलं सामा कज्जलं प्रियतोषितः कपालमालाभरणः कपालकरभूषणः कपालपात्रसन्तुष्ट कपालार्घ्यं परायणः कदम्बं पुष्पसम्पूज्य कबन्धपुष्पहोमदः कुलप्रिया कुलधर कुलधारकुलेश्वरः कौलव्रताधरकर्म कामकेलीप्रियक्रतुः कलहं ह्रीं मन्त्रवर्णं कलहं ह्रीं स्वरूपिणः कङ्कालभैरवो देवो कङ्कालभैरवेश्वरः कादम्बरी पानरत तथा कादम्बरी कलः करालभैरवानन्द करालभैरवेश्वरः करालकलधारार कपर्देशवरप्रदः करवीरप्रियप्राण करवीरप्रपूजनः कपालहादकालकण्ठ कुटस्थकोटराश्रयः करुणः करुणावास कौतुके कालिकापतिः कठिनः कोमलः कर्ण कृत्तिवासकलेवरः कलानिधि कीर्तिनाथ कामेन हृदयं गयं कृष्णकातिपदी कौल कुलचूडामणिकुलः कलाञ्जनसमाकार कालाञ्जननिवासिनः कौपीनधारि कैवर्त्य कृतवीर्यकपिध्वजः कामरूप कामगते कामयोगपरायणः कामसन्तरारण कामगेहनिवासिनः कालिकारमणः काली नायकः कालिकाप्रतिः कालिशः कालिकाकान्त कल्पमलातमत्तमः कुलटाचुम्बकोद्युक्त कलाटाकुचमर्दनः केरलाचारनिपुण करेलेन्द्रगृहस्थितः कस्तूरीतिलकानन्द कस्तूरीतिलकप्रियः कस्तूरीहेमसन्तुष्टा कस्तूरीतर्मणोद्यतः कस्तूरीमार्जनोद्युत्य कस्तूरीकुण्डमञ्जनः कामिनीपुष्पनिलय कामिनीपुष्पभूषणः कामिनीकुण्डसंलग्न कामिनीकुण्डमध्यगतः कामिनीमादनाराध्य कामिनीमाततोषतः काममञ्जरिणारणिता कामदेवप्रियात्तुरः कर्पूरमोदरुचिर कर्मदोमोदधारिणः कर्पूरमालाभरण कर्पूराण्णवमध्यगतः क्रक्कसक्रकराराध्य कपालपुष्परूपिणः कुलशः कुलशाकर्णी कुकसासङ्गतोषितः कुलाराच च मध्यस्थ्य काश्मीरकरवीभृतः कटुस्थः क्रूरदृष्टिश्च केशवासक्तमानसः कुम्भीनसः भूषणाढ्य कुम्भीनीवदनोद्यतः नाम्ना अष्टोत्तरशतं स्तुत्वा महाकालदेवं ककारलालि जगद्वन्द्यं गोपनीयं प्रयत्नतः य इदं पठते प्रातः त्रिसन्धं वा पठेन्नरः वाञ्छितं समवाप्नोति नात्र कार्या विचारणा लभते च देवानामपि दुर्लभं पूजाकाले जपन्ते च पठतेतविषेत्ततः यः पठेत् साधकाधीश कालिरूपो हि वर्षतः पठेद्वा पठयेद्वापि शृणोति श्रावयेदपि। भस्मसन्तबलेनाद्देवी सर्वग्रहविनाशनं दब्धा पुत्रलभं देवी नात्र कार्या विचारिणा। गोपनीयं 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 प्रयत्नतः। स्वरो निवार गोप्तव्यं न देयं यस्य कस्यचित्। महाकाल महाकाय महाकाल जगत्पते महाकाल महायोगेन महाकाल नमोस्तुते। महाकाल महादेव महाकाल महाप्रभो महाकाल महारुद्र महाकाल नमोस्तुते। महाकाल महाज्ञान महाकाल तपोहनं महाकाल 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 नमोस्तुते। भवाय च नमस्तुभ्यं शर्वाय च नमो नमः। रुद्राय च नमस्तुभ्यं पशूनां पतये नमः। उग्राय च नमस्तुभ्यं महादेव नमो नमः। भीमाय च नमस्तुभ्यं अब्दाये नमो नमः। ईश्वराय नमस्तुभ्यं तत्पुरुषाय वै नमो नमः। सद्योजाता नमस्तुभ्यं शुक्लवर्णा नमो नमः। अधःकालाग्निरुद्राय रुद्ररूपाय वै नमः। स्थित उत्पत्तिलयानां च हेतुरूपाय वै नमः। परमेश्वररूपस्त्वं नीलकण्ठ नमोऽस्तु ते। पवनाम नमस्तुभ्यं हुताशाय नमोऽस्तु ते। सोमरूप नमस्तुभ्यं सूर्यरूपं नमोऽस्तु ते। यजमान नमस्तुभ्यं आकाशाय नमो नमः। सर्वस्वरूप नमस्तुभ्यं विश्वरूप नमोऽस्तु ते। ब्रह्मरूपं नमस्तुभ्यं विष्णुरूपं नमोऽस्तु ते। रुद्ररूपं नमस्तुभ्यं महाकाल नमोऽस्तु ते। स्थावराय नमस्तुभ्यं जङ्गमाय नमो नमः। नम उभयं रूपाभ्यां शाश्वताय नमो नमः। हुङ्कारो हुङ्करं नमस्तुभ्यं निष्कलाय नमो नमः। महाकाल महाकाय महाकाल जगत्पते महाकाल महायोगिन महाकाल नमोऽस्तु ते। ॐ नमः इति। ॐ कुं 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 शब्दरतः क्रुं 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 परायणः कविकण्ठस्थित कैं ह्रीं हुं कं कं कविपूर्णः कपालं कज्जलं सामा कज्जलं प्रियतोषितः कपालमालाभरणः कपालकरभूषणः कपालपात्रसन्तुष्ट कपालार्घ्यं परायणः कदम्बं पुष्पसम्पूज्य कबन्धपुष्पहोमदः कुलप्रिया कुलधर कुलधारकुलेश्वरः कौलव्रताधरकर्म कामकेलीप्रियक्रतुः कलहं ह्रीं मन्त्रवर्णं कलहं ह्रीं स्वरूपिणः कङ्कालभैरवो देवो कङ्कालभैरवेश्वरः कादम्बरी पानरत तथा कादम्बरी कलः करालभैरवानन्द करालभैरवेश्वरः करालकलधारार कपर्देशवरप्रदः करवीरप्रियप्राण करवीरप्रपूजनः कपालहादकालकण्ठ कुटस्थकोटराश्रयः करुणः करुणावास कौतुके कालिकापतिः कठिनः कोमलः कर्ण कृत्यवासकलेवरः कलानिधि कीर्तिनाथ कामेन हृदयं गयं कृष्णकातिपदी कौल कुलचूडामणिकुलः कलाञ्जनसमाकार कालाञ्जननिवासिनः कोपीनधारि कैवर्त्य कृतवीर्यकपिध्वजः कामरूप कामगते कामयोगपरायणः कामसन्तरारण कामगेहनिवासिनः कालिकारमणः काली नायकः कालिकाप्रतिः कालिशः कालिकाकान्त कल्पमलातमत्तमः कुलटाचुम्बकोद्युक्त कलाटाकुचमर्दनः केरलाचारनिपुण करेलेन्द्रगृहस्थितः कस्तूरीतिलकानन्द कस्तूरीतिलकप्रियः कस्तूरीहेमसन्तुष्टा कस्तूरीतर्मणोद्यतः कस्तूरीमार्जनोद्युत्य। कस्तूरीकुण्डमञ्जनः कामिनीपुष्पनिलय कामिनीपुष्पभूषणः कामिनीकुण्डसंलग्न कामिनीकुण्डमध्यगतः कामिनीमादनाराध्य कामिनीमाततोषतः काममञ्जरिनारणिता कामदेवप्रियात्तुरः कर्पूरमोदरुचिर कर्मदोमोदधारिणः कर्पूरमालाभरण कर्पूरार्णवमध्यगतः क्रक्कसक्रकराराध्य कपालपुष्परूपिणः कुलशः कुलशाकर्णी कुकसासङ्गतोषितः कुलाराच च मध्यस्थ्य काश्मीरकरवीभृतः कटुस्थः क्रूरदुष्टिश्च केशवासक्तमानसः कुम्भीनसः भूषणाढ्य कुम्भिनीवदनोद्यतः नाम्ना अष्टोत्तरशतं स्तुत्वा महाकालदेवं ककारलालिजगद्वन्द्यं गोपनीयं प्रयत्नतः। य इदं पठते प्रातः त्रिसन्धं वा पठेन्नरः वाञ्छितं समवाप्नोति नात्र कार्या विचारणा लभते च देवानामपि दुर्लभं पूजाकाले जपन्ते च पठतेत विषेत्ततः। यः पठेत् साधकाधीश कालिरूपो हि वर्षतः पठेद् वा पठयेद्वापि शृणोति श्रावयेदपि। भस्मसन्तबलेनाद्देवी सर्वग्रहविनाशनं दब्धा पुत्रलभं देवी नात्र कार्या विचारिणा गोपनीयं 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 प्रयत्नतः स्वरो निवार गोप्तव्यं न देयं यस्य कस्यचित्। महाकाल महाकाय महाकाल जगत्पते महाकाल महायोगेन महाकाल नमोस्तुते। महाकाल महादेव महाकाल महाप्रभो महाकाल महारुद्र महाकाल नमोस्तुते। महाकाल महाज्ञान महाकाल तपोहनं महाकाल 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 नमोस्तुते। भवाय च नमस्तुभ्यं शर्वाय च नमो नमः रुद्राय च नमस्तुभ्यं पशूनां पतये नमः उग्राय च नमस्तुभ्यं महादेव नमो नमः भीमाय च नमस्तुभ्यं अब्दाये नमो नमः ईश्वराय नमस्तुभ्यं तत्पुरुषाय वै नमो नमः सद्योजाता नमस्तुभ्यं शुक्लवर्णा नमो नमः अधःकालाग्निरुद्राय रुद्ररूपाय वै नमः स्थित उत्पत्तिलयानां च हेतुरूपाय वै नमः परमेश्वररूपस्त्वं नीलकण्ठ नमोऽस्तु ते। पवनाम नमस्तुभ्यं हुताशाय नमोऽस्तु ते। सोमरूप नमस्तुभ्यं सूर्यरूपं नमोऽस्तु ते। यजमान नमस्तुभ्यं आकाशाय नमो नमः सर्वस्वरूप नमस्तुभ्यं विश्वरूप नमोऽस्तु ते। ब्रह्मरूपं नमस्तुभ्यं विष्णुरूपं नमोऽस्तु ते। रुद्ररूपं नमस्तुभ्यं महाकाल नमोऽस्तु ते। स्थावराय नमस्तुभ्यं जङ्गमाय नमो नमः नम उभयं रूपाभ्यां शाश्वताय नमो नमः हुङ्कारो हुङ्करं नमस्तुभ्यं निष्कलाय नमो नमः। महाकाल महाकाय महाकाल जगत्पते महाकाल महायोगीन महाकाल नमोऽस्तु ते। ॐ नमः इति।